इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः गणेश हेगडे। आदौ मुख्यवार्ताः। केन्द्रीय वित्तमन्त्रिणा निर्मला सीतारमणेन उक्तं यत् उपयुक्तैः समये नीतिनिर्णयैः आर्थिकसुधारैश्च भारतदेशः कोविड संकटात् बहिरागतः। केन्द्रसर्वकारेण अग्रिम आदेशपर्यन्तं पलाण्डुनिर्यातप्रतिबन्धः विस्तारितो वर्तते। जम्मूकश्मीरे सुरक्षाबलेन श्रीनगरे निषिद्ध आतंकवादी संघटनस्य जैशे मोहम्मद इत्यस्य आतंकवादी गतिविधेः मूलोत्पाटनं, चतुर्णाम् आततायिनां निगडनं च विहितम्। मास्को नगरे आतंकवादिनाम् आक्रमणे मृतकानां संख्या 33,100 अभवत्। अपि च फीफा इत्यनेन जापान उत्तर कोरिया देशयोः मध्ये मंगलवासरे प्योंगयांग नगरे संभावित निर्णायक द्वन्द्वं निरस्तीकृतम्। अथ वार्ताः विस्तरेण। केन्द्रीय वित्तमन्त्रिणा निर्मला सीतारमणेन उक्तं यत् उपयुक्तैः समये नीतिनिर्णयैः आर्थिकसुधारैश्च भारतदेशः कोविड संकटात् बहिरागतः। अद्य बेंगलुरुनगरे विचारकमञ्चस्य सत्रं सम्बोधयन्ती सा अवदत् यत् अद्य वैश्विकसमुदायः भारतस्य आपत्कालीन भूमिकायाः कृते, द्रुतगत्यां वर्धमानायाः अर्थव्यवस्थायाः कृते च प्रशंसां कुर्वन् वर्तते। 2020 वर्षात् 2022 वर्षं यावत् कोविड महामारी ततः परं रूस यूक्रेन देशयोः युद्धेन सम्पूर्णे विश्वे आर्थिक संकटः अभवत्। परञ्च भारतेन निर्धनेभ्यः खाद्यान्नं प्रदत्तम्, MSME संस्थानां कृते सहयोगः प्रदत्तः, आर्थिक सुधारेण व्यवस्था पारदर्शिता, व्यापारे सुगमता च आगता। केन्द्र सर्वकारेण अग्रिम आदेशपर्यन्तं पलाण्डु निर्यात प्रतिबन्धः विस्तारितो वर्तते। अन्तर्देशीय उपलब्धतां वर्धयितुं पलाण्डु मूल्यस्य नियन्त्रणाय च एषः निर्णयः कृतः अस्ति। विदेश व्यापार महानिदेशालयेन अधिसूचनायाम् उक्तं यत् पलाण्डु निर्यात प्रतिबन्धः ऐषमः मार्च मासस्य 31 यावत् स्थापितः आसीत्। अधुना अग्रिम आदेशपर्यन्तं तस्य विस्तारः क्रियते। गतवर्षस्य डिसेम्बर मासे सर्वकारेण पलाण्डु निर्याते प्रतिबन्धः कृतः आसीत्, परन्तु मित्रदेशेभ्यः पलाण्डु निर्यातस्य अनुमतिः प्रकाराणान्तरेण कृता वर्तते। जम्मूकश्मीरे सुरक्षाबलेन श्रीनगरे चतुर्णाम् आतंकवादीनां सहकारिणां निगडनं कृत्वा निषिद्ध आतंकवादी संघटनेन जैशे मोहम्मद इत्यनेन सह सम्बद्ध प्रमुख आतंकवादी गतिविधेः मूलोत्पाटनं कृतमस्ति। विशिष्टसूचनाया कार्यं कृत्वा नावगाम पुलिस संस्थानस्य अधिकारक्षेत्रे केनिहामा क्षेत्रे श्रीनगर आरक्षिदलं 50 राष्ट्रीय राइफल्स वैली QRT 29 बटालियन सीमा सुरक्षा बलैश्च समाविष्टं संयुक्तं चलवाहन निरीक्षण स्थलं स्थापितमासीत्। निरीक्षणकाले संयुक्तपक्षेण एकं यानम् अवरुद्ध्य 4 आतंकवादिनः गृहीताः। प्रारम्भिक अन्वेषणस्य समये ज्ञातं यत् गृहीताः आतंकवादिनः निषिद्ध आतंकवादी संघटनेन जैशे मोहम्मद इत्यनेन सह सम्बद्धाः सन्ति। तेषां विरुद्धं नावगामस्य आरक्षिस्थात्रे प्रासंगिक खण्डानाम् अन्तर्गतं प्रकरणं पञ्जीकृतमस्ति। अग्रे अन्वेषणं प्रचलति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूस् ऑन AIR चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। मास्को नगरस्य क्रोकस नगरभवने आतंकवादिनाम् आक्रमणे मृतकानां संख्या 33,100 अभवत्। रूसदेशेन अन्वेषणसमितेः उद्धरणं कृत्वा रूसी राज्यमाध्यमेन तास् इत्यनेन उक्तं यत् अन्वेषणं प्रचलति, संगीतभवनात् मलिनावशेषस्य च निष्कासनं प्रचलति। रूसस्य स्वास्थ्य मन्त्रालयस्य अनुसारं 47,100 जनाः घातिताः अभवन्।
रूसदेशेन उक्तं यत् 4 भुशुण्डीधारकैः सह 11 जनाः गृहीताः। अत्र भारते रूसदूतावासेन आतंकवादीनाम् आक्रमणस्य पीडितानां परिवारेभ्यः शोकं प्रकटयितुं जनानां कृते अन्तर्जालीय शोकपुस्तकम् आरब्धम् अस्ति। अस्मिन् अन्तर्जालपुस्तके जनाः स्वस्य शोकसन्देशं वा मृतकं प्रति स्वस्य समर्थनं सहानुभूतिं च टिप्पणीविभागे लिखितुं शक्नुवन्ति। क्राकस् नगरस्य सभागृहे आतंकवादीनाम् आक्रमणस्य उत्तरदायित्वम् इस्लामिक स्टेट खोरासान इति आतंकवादी संघटनेन स्वीकृतं वर्तते। रूसस्य सुरक्षासेवायाः कथनानुसारम् आक्रमणकारिणः यूक्रेनदेशसम्बद्धाः आसन्, अतः ते समीपस्थं देशं यूक्रेनदेशं प्रति पलायनं कुर्वन्तः आसन्। यूक्रेनदेशेन आक्रमणे स्वस्य संलग्नतायाः आरोपाः लज्जाजनकाः इति वर्णिताः। इदानीम् अमेरिकादेशेन उक्तं यत् इस्लामिक स्टेट खोरासान इत्यस्य कथनं विश्वसनीयमस्ति, तथा च यूक्रेनदेशः अस्य आक्रमणस्य उत्तरदायी नास्ति इति विश्वसिति। पूर्वभारतीय वायुसेना प्रमुखः आर भदौरिया अत आन्ध्रप्रदेशस्य युवजन श्रमिकहेतु कांग्रेस पार्टी YSRPC इति दलस्य पूर्वसांसदः वरप्रसाद राव वेलागालपल्ली अद्य नवी दिल्ली नगरे भाजपा महासचिव विनोद तावडे वर्यस्य केंद्रीय मंत्रिणः अनुराग सिंह ठाकुरस्य च उपस्थितौ भारतीय जनता पक्षे सम्मिलितवन्तौ। पाकिस्तानस्य विदेशमन्त्री मोहम्मद इशाक डारः अवदत् यत् तस्य देशः भारतेन सह व्यापारसम्बन्धं पुनः संस्थापनाय गभीरेण विचारयिष्यति, यत् ऊनविंशत्यधिक-2000 वर्षस्य अगस्त मासात् एव स्थगितमासीत्। श्री डारः लंडन नगरे वार्ताहराणां सम्मेलने अवदत् यत् पाकिस्तानदेशीयाः उद्यमिनः भारतेन सह व्यापारं पुनरावर्तयितुम् इच्छन्ति। तस्य वचनेन भारतस्य प्रति पाकिस्तानस्य कूटनीतिकदृष्टिकोणे सम्भाव्य परिवर्तनस्य संकेतो दृश्यते। ध्येयं वर्तते यत् भारतसर्वकारेण 77+300 इति अनुच्छेदस्य अपसारणानन्तरं जम्मूकश्मीरं केन्द्रशासित राज्ययोः रूपे विभजनानन्तरं च इस्लामाबादेन नवदिल्ल्या सह राजनयिकसम्बन्धाः न्यूनीकृताः आसन्। नवदिल्ल्या पाकिस्तानदेशं प्रति स्पष्टीकृतं यत् जम्मूकश्मीर लद्दाखयोः सम्पूर्ण केन्द्रशासितप्रभागाः भारतस्य अभिन्नाः अविच्छिन्नाः च भागाः सन्ति। नवदिल्ल्या एतदपि प्रतिपादितं यत् भारत सर्वकारेण जम्मूकश्मीरस्य केन्द्रीय क्षेत्रे सामाजिक आर्थिक विकासं सुशासनं च सुनिश्चेतुं क्रियमाणाः संवैधानिक निर्णयाः उपायाश्च अस्माकं निजविषयाः सन्ति। अद्य विश्व क्षयरोग दिवसः वर्तते। यदा प्रथमवारं क्षयरोगजनकजीवाणुः आविष्कृतः तस्य दिवसस्य वार्षिकोत्सवः मार्च मासस्य 24 दिनाङ्के भवति। प्रतिवर्षम् अस्मिन् दिने सम्पूर्णविश्वे क्षयरोग दिवसः आचर्यते, यस्य उद्देश्यं क्षयरोगः तस्य प्रसारं कथं निवारयितुं शक्यते इति च जनजागरूकतायाः वर्धनम्। क्षयरोगः माइकोबैक्टीरियम ट्यूबरक्लोसिस जीवाणुजन्यः तथा च शरीरे फुफ्फुसाः सर्वाधिकं प्रभाविताः अंगाः सन्ति। क्षयरोगः गभीरस्य अन्येषु शरीरस्य अन्येषु भागेषु यथा वृक्कं, मेरुदण्डं, मस्तिष्कं च प्रभावितुं कर्तुं शक्यते। दुर्बल प्रतिरक्षातन्त्रं, मधुमेहः, कुपोषणं, तम्बाकूपयोगः च इत्यादयः कारकाः क्षयरोगं वर्धयितुं शक्नुवन्ति। 2018 वर्षे अस्मिन् दिने डॉक्टर रॉबर्ट कोच इत्यनेन क्षयरोगस्य उत्तरदायी जीवाणुः माइकोबैक्टीरियम ट्यूबरक्लोसिस इति चिह्नितः। प्रथमः विश्व क्षयरोग दिवसः 93-90 वर्षे आधिकारिकतया आचरितः। ततः परम् अयं वार्षिकः कार्यक्रमः अभवत्। IPL इत्यस्य क्रिकेट मालिका प्रतिस्पर्धायां राजस्थान रॉयल्स इत्यनेन दलेन लखनऊ सुपर जायंट्स इत्येतं दलं विरुध्य चतुस्तोभानां हानिपुरस्सरं 77-100 धावनाङ्कानां लक्ष्यं समुपस्थापितम्। फीफा इति अन्ताराष्ट्रिय पादकन्दुक महासंघेन जापान उत्तर कोरिया देशयोः मध्ये मंगलवासरे प्योंगयांग नगरे संभावित निर्णायकद्वन्द्वं निरस्तीकृतम् इति वार्ताः।